श्री अन्नपूर्णेश्वरी अष्टोत्तर ॐ अन्नपूर्णाय नमः ॐ शिवाय नमः ॐ देव्ये नमः ॐ भीमाय नमः ॐ पुष्ठ्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञाय नमः ॐ पार्वत्यै नमः ॐ दुर्गाय नमः ॐ शर्वाण्यै नमः ॐ शिववल्लभाय नमः ॐ वेदवेद्याय नमः ॐ महावेद्यायै नमः ॐ विद्यादात्रे नमः ॐ विशारदाय नमः ॐ कुमारय नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्म्ये नमः ॐ श्रीये नमः ॐ भयहारिण्यै नमः ॐ भवानिन्ये नमः ॐ विष्णुजनन्ये नमः ॐ ब्रह्मादिजनन्ये नमः ॐ गणेशजनन्ये नमः ॐ शक्त्यै नमः ॐ कुमारजनन्ये नमः ॐ शुभाय नमः ॐ भोगप्रदायै नमः ॐ भगवत्यै नमः ॐ भक्ताभीष्टप्रदायिन्ये नमः ॐ भवरोगहरायै नमः ॐ भव्यायै नमः ॐ परममङ्गलाय नमः ॐ ॐे नमः ॐ चञ्चलाय नमः ॐ गौर्ये नमः ॐ चारुचन्द्रकलाधराय नमः ॐ विशालाक्ष्ये नमः ॐ विश्वमात्रे नमः ॐ विश्ववन्द्याय नमः उदासिन्ये नमः ॐ आर्याय नमः बाणनिलयाय नमः ॐ ॐद्वाण्ये नमः ॐ कमलासनाय नमः ॐ शुभप्रदाय नमः ॐ शुभवर्ताय नमः ॐ वृत्तपीनपयोधयाय नमः ॐ अम्बायै नमः ॐ संसारमथिन्ये नमः ॐडानन्ये नमः ॐ सर्वमङ्गलाय नमः ॐ विष्णुसंसेविताय नमः ॐ सिद्धाय नमः ॐ ब्रह्मिण्ये नमः ॐ सुरसेविताय नमः ॐ परमानन्ददायिन्ये नमः ॐ शान्ताय नमः ॐ परमानन्दरूपिण्ये नमः ॐ परमानन्दजनन्ये नमः ॐ पराय नमः ॐ आनन्दप्रदायिन्ये नमः ॐ परोपकरनिरतकाय नमः परमाय नमः ॐ भक्तवत्सलाय नमः ॐ शुभलक्षणसम्पन्नाय नमः ॐ शुभा सौभाग्यनिलयाय नमः ॐ शुभदाय नमः ॐ रतिप्रियाय नमः ॐ चण्डिकाय नमः ॐ चण्डमन्थिन्ये नमः ॐ चण्डदर्पनिवारिण्ये नमः ॐ साध्वे नमः चन्द्राग्निनयनाय नमः ॐ सत्ये नमः ॐ पुण्डरीकार्कराय नमः ॐ पूर्णाय नमः ॐ पुण्यदाय नमः ॐ पुण्यरूपिण्ये नमः ॐ मयातीताय नमः ॐ श्रेष्ठमयायै नमः ॐ श्रेष्ठधर्माय नमः ॐ आत्मवन्दितायै नमः सङ्गरहिताय नमः ॐ सृष्टिहेतवे नमः ॐ कदर्पिणे नमः ॐ ॐषारूढाय नमः ॐ शूलहस्ताय नमः ॐ स्थितिसंहारकारिण्ये नमः ॐ मन्दस्मिताय नमः ॐ स्कन्दमात्रे नमः ॐ शुद्धचित्तये नमः ॐ मुनिस्तुत्याय नमः ॐ भगवत्यै नमः ॐ दक्ष्याय नमः ॐ दक्षाध्वरविनाशिन्ये नमः सर्वार्थदात्रे नमः ॐ सावित्रे नमः ॐ सदाशिवकुटुम्बिन्ये नमः ॐ नित्यसुन्दरसर्वाङ्गे नमः सच्चिदानन्दलक्षणाय नमः ॐ पूर्णचन्द्र भवताय नमः ॐ पूर्णचन्द्रनिशम्भाकाय नमः ॐ शुभानन्दगुर्णावाय नमः ॐ माताण्डनयनाय नमः ॐ असृष्ट्याय नमः इति श्री अन्नपूर्णेश्वरि अष्टोत्तरसम्पूर्णम् सर्वे जना सुखिनो भवन्तु